महाभारतं भीमेन कृतम् आक्रमणम्। पाण्डवानां विषये धृतराष्ट्रः यत् पृष्टवान् तस्य उत्तररूपेण सञ्जयः उक्तवान्, राजन्, पाण्डवाः यन्त्रतन्त्रशक्तिमन्तः तु सर्वथा न। ते युद्धे स्वशक्तिं परिचाययन्तः सन्ति तावदेव। तेषां सद्व्यवहारः एव तान् विजयिनः करोति। भवतः पुत्राः तु दुष्कृत्यानि कृतवन्तः। तानि एव विषवृक्षायमानानि तान् मारयन्ति। भवन्तं कियन्तः जनाः हितं न बोधितवन्तः। किं भवता तेषां वचनं पालितम्? विदुरः, भीष्मः, द्रोणः इत्यादयः अहं च भवन्तं विवेकं बोधयितुं प्रयत्नं कृतवन्तः, किन्तु अस्माकं वचनानि भवते न अरोचन्त। भवता अहं यथा पृष्टः तथैव दुर्योधनेन अपि भीष्मः पृष्टः अस्ति इति। अनन्तरं सः भीष्मदुर्योधनयोः वार्तालापं विवृतवान्। दुर्योधनः भीष्मम् अपृच्छत्, भवान्, द्रोणः, कृपाचार्यः, अन्ये महारथिनः च प्राणान् पणीकृत्य अस्मत्पक्षस्य जयार्थं युद्धं कुर्वन्तः सन्ति। तथापि पाण्डवानां पुरतः भवतां सामर्थ्यं कान्तिहीनम् इव दृश्यते। एतस्य किं कारणम् इति। तदा भीष्मः अवदत्, वत्स, मया एतस्य कारणम् इतः पूर्वम् एव बहुवारम् उक्तम्। एवं स्थिते अपि पुनः वदामि, शृणोतु। कृष्णः पाण्डवानां सहायकत्वेन यावत् तिष्ठति तावत् तान् जेतुं कोऽपि न शक्नोति। पाण्डवैः सह सन्धिः एव उचितः मार्गः। सन्धिः कृतः चेदेव भवान् अनुजैः सह सुखेन स्थातुम् अर्हति इति। तदनन्तरं सः विश्वोपाख्यानं श्रावितवान्। पूर्वं कदाचित् ब्रह्मा गन्धमादनपर्वते उपविष्टः आसीत्। देवताः ऋषयः च तं परितः स्थिताः आसन्। तत्काले तैः आकाशे गच्छत् एकं प्रकाशमानं विमानं दृष्टम्। ब्रह्मा तत् दृष्ट्वा हस्तौ योजयित्वा ध्यानम् अकरोत्। एतत् दृष्ट्वा देवाः ऋषयः चापि उत्थाय नमस्कारं कृतवन्तः। ब्रह्मा विमानस्थं स्तुवन् प्रार्थयत्, हे देव, भवान् स्वस्य अंशं भूलोकं सम्प्रेक्ष्य यदुवंशं जन्म कारयित्वा एतस्य जगतः कल्याणं साधयतु इति। भवतः आशयः मया अवगतः, अतः तदनुगुणम् एव करिष्यामि इति उक्तवान् विमानस्थः। ततः विमानम् अदृश्यताम् अगच्छत्। तदा देवाः ऋषयः च ब्रह्माणम् अपृच्छत्, पितामह, भवता कः प्रार्थितः? किमर्थं तथा प्रार्थितः इति। ब्रह्मावदत्, विमाने भगवान् विष्णुः आसीत्। सः एव प्रार्थितः मया। दैत्याः, दानवाः, राक्षसाः च इदानीं भूलोके जन्म प्राप्तवन्तः सन्ति। तेषां वधार्थं नरनारायणाभ्यां भूलोके अवतारः प्राप्तव्यः अस्ति। ताभ्यां सह केचन देवाः अपि भूलोके जन्म प्राप्नुयुः। तान् जेतुं कोऽपि न शक्नोति, किन्तु मानवेषु केचन एतत् तथ्यम् अजानन्तः तान् जेतुं व्यर्थप्रयत्नं करिष्यन्ति इति। भीष्मः एतां कथां श्रावयित्वा दुर्योधनम् अवदत्, भवान् राक्षसांशेन युक्तः स्यात्। अतः एव भवता कृष्णार्जुनयोः वैरं सम्पादितम् अस्ति इति भाति इति। एतदनन्तरं सर्वे स्वस्वशिबिरं गत्वा विश्रान्तिं स्वीकृतवन्तः। युद्धस्य पञ्चमं दिनम् आरब्धम्। उभयपक्षीयाः अपि सेनाव्यूहं रचयित्वा युद्धार्थं सज्जाः जाताः। कौरवैः मकरव्यूहः रचितः आसीत्, पाण्डवैश्च श्येनव्यूहः। पाण्डवानां व्यूहस्य अग्रभागे भीमः, शिखण्डी, धृष्टद्युम्नः च स्थिताः आसन्। तेषां पृष्ठतः सात्यकिः, अर्जुनश्च स्थितौ आस्ताम्।
युद्धक्षेत्रे दुर्योधनः द्रोणम् अवदत्, आचार्य, अद्य भवता पाण्डवानां वधः करणीयम् इति। एतत् वचनं श्रुत्वा द्रोणः आवेशं प्राप्य सात्यकीं सम्मुखीकृतवान्। सात्यकेः साहाय्यार्थं भीमः उपस्थितः। तदा द्रोणस्य साहाय्यार्थं भीष्मः शल्यः च उपस्थितौ जातौ। भीष्मद्रोणयोः प्राबल्यं दृष्ट्वा अभिमन्युः उपपाण्डवाः शिखण्डी च अग्रे आगतवन्तः। भीष्मः शिखण्डिना सह युद्धं निराकृत्य पार्श्वं गतवान्। तदा द्रोणः शिखण्डिना सह युद्धम् आरब्धवान्। उभयोः अपि घोरं युद्धं प्रवृत्तम्। तयोः सह आगताः वीराः अपि शौर्येण युद्धं कृतवन्तः। एतस्य परिणामतः उभयपक्षे अपि असङ्ख्याः सैनिकाः प्राणैः वियुक्ताः जाताः। पञ्चमे दिने यत् युद्धं प्रवृत्तम् तस्य प्रमुखघटनाः नाम अश्वत्थामार्जुनयोः युद्धम्। एतस्मिन् युद्धे अर्जुनः अश्वत्थाम्नः कवच बाणादीन् खण्डितवान्। तथापि अश्वत्थामा अविचलः सन् शौर्येण युद्धम् अकरोत्। गुरुपुत्रस्य एतस्य वधः मया न करणीयः इति विचिन्त्य अर्जुनः अश्वत्थाम्नः वधविचारं परित्यक्तवान्। अन्यैः वीरैः सह युद्धार्थम् अन्यत्र गतवान् च। एतस्मिन् दिने भीमदुर्योधनयोः अपि घोरं युद्धं प्रवृत्तम्। तस्मिन् दिने सात्यकेः पराक्रमः विशेषतः व्यराजत। तस्य बद्धार्थं दुर्योधनः अनेकान् रथान् प्रेषितवान्। सात्यकिः स्वीयैः अस्त्रैः तान् रथस्थान् सम्यक् अपीडयत्। रथिनां नायकेन भूरिश्रवसा सह युद्धम् आरब्धवान्। भूरिश्रवाः कश्चन महारथः। तस्य युद्धकौशलं दृष्ट्वा सात्यकिसहायकाः सर्वे योद्धारः दिग्भ्रान्ताः। तावता सात्यकेः पुत्राः अग्रे आगत्य भूरिश्रवसं परितः स्थित्वा युद्धम् आरब्धवन्तः। किन्तु भूरिश्रवसः बाणैः प्रहृताः सन्तः ते अल्पे एव काले व्रणिताः सञ्जाताः। पुत्राणां दुरवस्थां दृष्टवतः सात्यकेः कोपः प्रवृद्धः। अतः सः भूरिश्रवसा सह पुनरपि युद्धम् आरब्धवान्। तत्र उभयोः अपि रथः भग्नः। तदा उभौ अपि भूमौ स्थित्वा खड्गेन युद्धं कृतवन्तः। तयोः घोरं युद्धं दीर्घकालं यावत् प्रवृत्तम्। अत्रान्तरे भीमः आगत्य सात्यकीं स्वस्य रथे उपवेशितवान्। दुर्योधनः अपि अग्रे आगत्य भूरिश्रवसं स्वरथे उपवेशितवान्। सूर्यास्तः यावत् आसन्नः तावता उभयपक्षीयम् अपि सैन्यं नितरां परिश्रान्तम् आसीत्। अतः सर्वे युद्धं स्थगयित्वा स्वशिबिरं गतवन्तः। षष्ठे दिने प्रातः पुनरपि युद्धम् अनुवृत्तम्। एतदवसरे पाण्डवाः मकरव्यूहम् अरचयन्। कौरवाः च क्रौञ्चव्यूहं रचितवन्तः। किन्तु उभौ अपि व्यूहौ दीर्घकालं न स्थितौ। आदौ एव भीमद्रोणयोः मध्ये युद्धम् आरब्धम्। द्रोणः बाणवर्षणेन भीमं सम्यक् अपीडयत्। एतस्मात् कुपितः भीमः द्रोणस्य सारथिम् अमारयत्। तथापि द्रोणः रथं स्वयं चालयन् पाण्डवसेनाम् अस्तव्यस्ताम् अकरोत्। एतदवसरे द्रोणः तस्य साहाय्यम् अकरोत्। एवम् एव भीमार्जुनौ सम्भूय कौरवसेनाव्यूहं भुञ्जयित्वा ताम् अस्तव्यस्ताम् अकुरुताम्। यथा यथा कालः गतः तथा तथा युद्धस्य तीव्रता सर्वत्र प्रसृता। भीमः भीष्मस्य उपस्थितिम् अपि अपरिगणय्य धृतराष्ट्रपुत्राणां वधः अद्य मया करणीयः एव इति निश्चित्य एकाकी एव कौरवसेनां हठात् प्रविष्टवान्। धृतराष्ट्रपुत्राः भीमं सजीवं ग्रहीतुं प्रयासं कृतवन्तः। एतज्ज्ञातवान् भीमः रथात् अवतीर्य
गदां गृहीत्वा कौरवसेनानाशनम् आरब्धवान्। द्रोणेन सह युद्धं कुर्वन् स्थितः धृष्टद्युम्नः दूरात् एव भीमस्य रथं दृष्टवान्। रथे तेन भीमः न दृष्टः। अतः सः द्रोणेन सह क्रियमाणं युद्धं परित्यज्य भीमस्य रथस्य समीपमागत्य सारथिं पृष्टवान्, भीमः कुत्र गतः इति। तदा सारथिः अवदत्, अत्रैव तिष्ठतु इति माम् आदिश्य भीमः एकाकी कौरवसेनां प्रविष्टवान् अस्ति इति। एवं तर्हि भीमः सङ्कटे पतितः स्यात् कदाचित् इति विचिन्त्य धृष्टद्युम्नः भीमेन गतं दिशम् अनुसृतवान्। गमनमार्गे विरोधम् उत्पादयतः गजान् सैनिकान् च संहारन् भीमः तेन दूरे दृष्टः। कौरववीराः भीमं परितः स्थित्वा बाणवर्षणं कुर्वन्तः आसन्। यदा धृष्टद्युम्नः भीमसमीपं गतवान् तदा भीमस्य शरीरतः रक्तधारा प्रवहति स्म। सः मृत्युदेवः इव दृश्यते स्म। धृष्टद्युम्नः झटिति तं स्वरथे उपवेशितवान्। तस्य शरीरे लग्नान् बाणान् सर्वान् आपनीय तं प्रेम्णा आलिङ्गितवान् च। अत्रान्तरे धृतराष्ट्रपुत्राः भीमं धृष्टद्युम्नं च युगपत् एव मारयितुम् इच्छन्तः तयोः उपरि आक्रमणं कृतवन्तः। निरन्तरं बाणप्रहारं प्राप्य अपि धृष्टद्युम्नः विचलितः न जातः। सः सम्मोहनास्त्रेण सर्वान् विसंज्ञान् कृतवान्। अत्रान्तरे तत्र उपस्थितः द्रोणः प्रज्ञास्त्रप्रयोगं कृत्वा विसंज्ञान् सर्वान् सचेतनान् कृतवान्। रणरङ्गे कुत्रचिदपि भीमं धृष्टद्युम्नं च अदृष्ट्वा युधिष्ठिरः चिन्ताक्रान्तः जातः। सः तयोः अन्वेषणार्थं साहाय्यार्थं च अभिमन्युप्रभृतीन् 12 योद्धान् प्रेषितवान्। तान् समीपम् आगतान् दृष्टवतोः भीम धृष्टद्युम्नयोः उत्साहः प्रवृद्धः। तत्काले एव द्रोणस्य बाणानां प्रहारं प्राप्य धावन् पिता द्रुपदः धृष्टद्युम्नेन दृष्टः। अतः सः द्रोणेन सह युद्धम् आरब्धवान्। एतस्मिन् युद्धे तदीयः सारथिः मृतः, रथश्च भग्नः। सः वेगेन गत्वा अभिमन्योः रथम् आरुह्य युद्धम् अनुवर्तितवान्। द्रोणेन क्रियमाणं पाण्डवसेनानाशनं दृष्ट्वापि भीमधृष्टद्युम्नौ द्रोणं निग्रहीतुं न शक्तौ। द्रोणस्य पराक्रमं दृष्ट्वा उभयपक्षीया सेना अपि तदीयप्रशंसामकरोत्। भीमः निग्रहीतव्यः एव इत्येषः विचारः पुनरपि दुर्योधनादीनां मनसि आगतः। किन्तु युधिष्ठिरेण प्रेषिताः अभिमन्युप्रभृतयः महावीराः तेषां प्रयत्नं व्यर्थीकृतवन्तः। समीपम् आगताः अपि दुर्योधनादयः मया न मारिताः इति खेदम् अनुभूतवान् भीमः। युद्धक्षेत्रस्य दक्षिणे भागे अर्जुनः एकाकितया एव युद्धं कुर्वन् शत्रुसेनां नाशयन् आसीत्। सूर्यः यदा अस्ताचलाभिमुखः जातः तदा पुनरपि दुर्योधनस्य मनसि विचारः आगतः यत् भीमः कथमपि ग्रहीतव्यः एव इति। अतः सः भीमाभिमुखं प्रस्थितवान्। भीमः तस्य छत्रं ध्वजं च नाशितवान्। तदा दुर्योधनः कृपाचार्यस्य रथे आश्रयं प्राप्तवान्। एतत् सर्वं यदा प्रचलत् आसीत् तदा उपपाण्डवाभिमन्यु धृष्टद्युम्नादयः धृतराष्ट्रपुत्रैः सह युद्धं कुर्वन्तः आसन्। एतस्मिन् भयङ्करयुद्धे कदुकृष्णः नाम वीरः मरणं प्राप्तवान्। अल्पे एव काले सूर्यास्तः जातः। उभयपक्षीयसेनायाम् अपि विरामापेक्षा उत्पन्ना। युद्धं स्थगयित्वा दुर्योधनः स्वशिबिरं प्रति गतवान्। किञ्चित्कालं विश्रान्तिसुखम् अनुभूय दुर्योधनः भीष्मम् अवदत्, आर्य, वयम्
अभेद्यान् व्यूहान् बहुधा रचितवन्तः। तथापि पाण्डवाः तान् लीलया भञ्जितवन्तः। अद्य तु भीमः अस्माकं व्यूहरचनां नाशयित्वा अस्मत्सेनां प्रविश्य मां बहुधा पीडितवान्। तस्य भयङ्करी आकृतिः मूर्च्छाजनिका अस्ति। मम मनः अनिष्टम् आशङ्कते। भवतः अनुग्रहः यदि स्यात् तर्हि एव अहं पाण्डवान् जेतुं शक्नुयाम् इति। तदा भीष्मः अवदत्, वत्स, भवतः विजयः भवेत् इत्येव खलु अहं मम सामर्थ्यं पूर्णतः उपयुज्य युद्धं कुर्वन् अस्मि। अहं शरीरेण भवत्पक्षीयः भूत्वा मनसा अन्यपक्षीयः भवितुं न अर्हामि। तथापि पाण्डवपक्षस्य सामर्थ्यातिशयः मया अङ्गीकरणीयः एव। पाण्डवपक्षीयाः योद्धारः महाशूराः अतिरथमहारथाः रणनिपुणाः च सन्ति। पूर्णेन मनसा युद्धं कुर्वन्ति ते। अतः तेषां पराजयः सर्वथा शक्यः। एतत् सर्वं जानन् अपि प्राणान् पणीकृत्य भवत्पक्षस्य जयार्थं युद्धं कुर्वन् अस्मि। भवतः निमित्तं त्रिलोकीम् अपि भस्मसात् कर्तुं सिद्धोऽस्मि अहम् इति। एतानि वचनानि श्रुत्वा दुर्योधनः सन्तुष्टः जातः। भीष्मः किञ्चित् कालं विचिन्त्य दुर्योधनं पुनः वदत्, भवतः जयार्थं यथाहं तथैव द्रोणः, शल्यः, कृतवर्मा, अश्वत्थामा, सोमदत्तः, सैन्धवः, विन्दानुविन्दौ, बाह्लीकः, बृहद्बलः, चित्रसेनः इत्यादयः महावीराः, महती रथसेना, गजसेना, अश्वसेना चापि सन्नद्धाः सन्ति। अस्माकं सर्वेषामपि शक्तिः देवसैन्यम् अपि जेतुं समर्था। तथापि भवतः हितं मनसि निधाय अहं किञ्चित् वदामि। समग्रया देवसेनया सह आगत्य देवेन्द्रः एव युद्धं करोति चेदपि पाण्डवानां पराजयः न सम्भविष्यति। अतः पाण्डवाः अस्माभिः जिताः स्युः इति चिन्तनम् एव सर्वथा अवास्तविकम् इति। एतदनन्तरं सः दुर्योधनस्य शरीरे जातानां व्रणानाम् उपशमनार्थं विशल्यकरणी नामकम् औषधं तस्मै दत्तवान्। अनुवर्तते